श्रीगणेशाय नमः। वक्रतुंड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। नायकं गुरुं भानु ब्रह्म विष्णु महेश्वर सरस्वती सर्वकार्यार्थसिद्धये। मुनिश महाभागः। महोदय। ध्येयमन्त्रं कारयतु। संस्कृत ध्येयमन्त्रः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय निजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। सर्वेभ्यो नमो नमः। धन्यवाद महोदय। धन्यवादः। भुवनेश महाभाग भवान् कथां श्रावयिष्यति अद्य एकाम्। अस्तु महोदय। भवान् सज्जां करोतु। अस्तु, कक्षायाः प्रारम्भपूर्वं वयम् एकं लघुगीतं श्रोष्यामः। तत्पश्चात् कक्षां प्रारम्भं करिष्यामः। ध्यानपूर्वकम्। परतन्त्री नगरी सौख्यं को लभते स्वावलम्बनात् सर्वं मन्ये सुलभं मम हस्ते। धनं लभेऽहं सुलभामि निद्रा उद्यमशीलः सततं वर्ते न च कदापि तन्द्रा।
कदा विजयतां मम भारतराष्ट्रम् कृषीवलोहं विख्यातेऽस्मिन् मम भारतदेशे सर्वेषामभ्युदयं कर्तुं सततमहं प्रयते सततमहं प्रयते सततमहं प्रयते। अस्तु, धन्यवादः सर्वेभ्यः। भवन्तः गीतं श्रुतवन्तः। अद्य अस्माकं कक्षायाः अनौपचारिकसत्रं वर्तते। अनौपचारिकसत्रम् इत्युक्ते अद्य कापि औपचारिकता अध्ययनस्य नास्ति। अद्य भवन्तः यम् इच्छन्ति तं श्रावयन्तु। कस्यापि कोऽपि प्रश्नः अस्ति तं पृच्छन्तु। कस्यापि कापि विशिष्टता अस्ति सः वदतु। हास्यकणिकां श्रावयतु। एतादृशी कक्षा अद्य वयं स्वीकरिष्यामः। कथाश्रवणेन भाषायां पुष्टता आगच्छति, नूतनानां शब्दानां ज्ञानं भवति, वाक्यस्य प्रयोगः कथं करणीयः, वाक्ये कीदृशः अस्माकं भावः भवेत् सम्भाषणे, तस्य प्रयोगमपि वयं जानीमः। अतः भाषां पोषणार्थं पुष्टार्थं कथानां श्रवणम् अस्माभिः करणीयं, श्रावणमपि करणीयं। सुनाना और सुनना दोनों ही चाहिए। अनेन भाषा अस्माकं पुष्टा भवति। तर्हि गतदिवसे अहम् उक्तवान् यत् भवन्तः एकां कथां सज्जीं कृत्वा आगच्छन्तु। अस्तु, आम्, एकः बिन्दुः इतोपि अवशिष्टम् आसीत्। यदि तर्हि यतोहि तस्य प्रयोग कथं करने इति अपि भवन्तः जानन्तु। दो बिंदु बचे थे हमारे संभाषण में कि यदि तर्हि वाला और एक यतोहि वाला। अस्तु, यदि तर्हि, यदि कक्षा भविष्यति तर्हि अहं कक्षायाम् आगमिष्यामि। यदि कक्षा भविष्यति तर्हि अहं कक्षायाम् आगमिष्यामि। यदि वृष्टिः भविष्यति तर्हि सस्यं सम्यक् भविष्यति। यदि कार्यम् अस्ति चेत् अहम् आगमिष्यामि। यदि बुभुक्षा अस्ति तर्हि भोजनं करोतु। यदि तर्हि एकं। द्वितीयमस्ति यद्यपि। यद्यपि तु भवन्तः ज्ञातवन्तः। यतोहि कक्षायां पठनम् आवश्यकम्। यतोहि पठनेन अस्मासु योग्यता आगच्छति। जीवने ध्यानम् आवश्यकम्। यतोहि ध्यानेन मनसि एकाग्रता आगच्छति। कार्यक्षेत्रे एकाग्रता आवश्यकम्। यतोहि एकाग्रतया कार्यं सम्यक् भवति। यतोहि। अस्तु, यतोहि का हिंदी में अर्थ होता है क्योंकि। हम लोग भाषा में क्योंकि का प्रयोग करते हैं ना। पढ़ना जरूरी है क्योंकि पढ़ने से ही बुद्धि आती है। यतोहि अध्ययनम् आवश्यकम्। यतोहि अध्ययनेन बुद्धिः आगच्छति। अस्तु, यतोहि इति स्वीकृत्य भवन्तः वाक्यानि वदन्तु। यतोहि। यदि अभ्यासं करोमि तर्हि यतो हि संस्कृत संभाषणं आवश्यकमस्ति। करिष्यामि। आमाम्, समम्। अहं कक्षायां पठामि यतोहि मम संस्कृतभाषायां रुचि अस्ति। क्योंकि मेरी संस्कृत भाषा में एवं प्रकारेण भवन्तः प्रयोगं कर्तुं शक्नुवन्ति। अन्येपि वदन्तु। यतोहि यदि अतिवृष्टिः भवति तर्हि सर्वनाशः भवति। आम्, उत्तमम्। यदि तर्हि
यदि भवती संस्कृतं पठिष्यति तर्हि भवती संस्कृतं वदिष्यति। यदि तर्हि यदि भवन्तः सम्यक् रूपेण अध्ययनं करिष्यन्ति चेत् उत्तीर्णाः भविष्यन्ति। यदि तर्हि अस्तु वदन्तु अन्येपि। यदि आमां प्रह्लाद महोदय वदतु भवान्। यदि अहं विद्यालये गच्छामि तर्हि अध्ययनं करोमि। आमाम् अस्तु एवं प्रकारेण भवन्तः वाक्यानां प्रयोगं कर्तुं शक्नुवन्ति। धन्यवादः। अद्य वयं कथानां श्रवणं करिष्यामः। भवन्तः कथानां सज्जा कृत्वा आगतवन्तः तर्हि सर्वप्रथमं कः श्रावयिष्यति? आप लोग कहानियाँ संस्कृत में लिख करके लाए होंगे, पास हैं? आं महोदय। आं महोदय। तर्हि प्रारम्भं कुर्मः। सर्वप्रथमं मास्तु महोदय। अंजलि कुशवा भगिनी भवती श्रावयितुं शक्नोति? आं महोदय, अहम् एकं गीतं गायामि। अस्तु गायतु। आमां संस्कृतस्य गङ्गा प्रवहति, देवोऽपि संस्कृतं कथयति। संस्कृतस्य गङ्गा प्रवहति, देवोऽपि संस्कृतं कथयति। प्रचारयन्तु देवी भाषा सदा वदन्तु पश्यन्तु यस्य मानद्देशो भारती आकारयति। संस्कृतस्य गङ्गा प्रवहति, देवोऽपि संस्कृतं कथयति। संस्कृति संरक्षाय जीवन संस्कृतम् अनिवार्यम्। संस्कृतम् अनिवार्यम्। यतो हि संस्कृतेन यज्ञ कर्म धर्म संभवम्। यतो हि संस्कृतेन यज्ञ कर्म धर्म संभवम्। नमस्तुते नमस्तुते हे शूरे भारती नमस्तुते। हे शूरे भारती नमस्तुते। संस्कृतस्य गङ्गा प्रवहति, देवोऽपि संस्कृतं कथयति। शास्त्र संरक्षाय जीवन संस्कृतम् अनिवार्यम्। संस्कृतम् अनिवार्यम्। यतो हि संस्कृतेन आत्मचिन्तनं हि सम्भवम्। यतो हि संस्कृतेन आत्मचिन्तनं हि सम्भवम्। नमस्तुते नमस्तुते हे शूरे भारती नमस्तुते। हे शूरे भारती नमस्तुते। संस्कृतस्य गङ्गा प्रवहति, देवोऽपि संस्कृतं कथयति। धन्यवादः महोदय। अस्तु बहु धन्यवादः। बहु उत्तमं रूपेण भवती गीतवती। अस्तु तत्पश्चात् अहम् एकं चतुर्निमेषात्मकं नाटकं दर्शयितुम् इच्छामि। भवन्तः नाटकं जानन्ति? आं महोदय। तर्हि एकं आम गुरुजी। एक 4 मिनट का नाटक है, संस्कृत में वो देखेंगे। उसके बाद में फिर भुवनेश महोदय एक कथा सुनाएंगे, फिर आप सभी का क्रम आता जाए। अरे आगच्छतु भोः। गच्छतु भोः, अम्बामुत्थापयतु। श्रीरामचन्द्र कृपाल। आवाज आ रही है? आं महोदय। आं महोदय। आम गुरुजी। अरे न उत्तिष्ठति, गच्छतु क्रीडतु गच्छतु। श्रीरामचन्द्र कृपाल क्षम्यतां
क्षम्यतां प्रभु क्षम्यतां किं वदामि अरे देवी अरे टप्पू के अम्बा अरे अरे मैडम जी अरे देवी ये उत्तिष्ठतु आप देखेंगे ये इदानीमपि शयनं करोति पश्यतु 9:00 अभूवत् उत्तिष्ठामि भो टप्पु विद्यालयं गमिष्यति तयार करोतु अस्तु तयार करोमि वदामि अहं तु विवाहं कृत्वा स्वजीवनं नाशितवती अरे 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 एवं किमर्थं वदति अरे सर्वे शृण्वन्ति किमर्थं न वदामि मायावती विवाहं न कृतवती उत्तरप्रदेशस्य मुख्यमन्त्री अभवत् जयललिता विवाहं न कृतवती तमिलनाडु मुख्यमन्त्री प्रदेशस्य अभवत् अहं जानामि उमा भारती विवाहं न कृतवती मध्यप्रदेशस्य मुख्यमन्त्री अभवत् ममता बनर्जी अरे भैया ममता बनर्जी विवाहं न कृतवती पश्चिम बंगालस्य मुख्यमन्त्री अभवत् लता मंगेशकर अपि विवाहं न कृतवती सर्वश्रेष्ठ गायिका अस्ति अरे पश्यतु भवत्याः तु केवल मुख्यमंत्री पदं गतं परन्तु अहं तु विवाह कारणात् सर्वं बड़का पदं नष्टम् अभवत् चलतु हम ना होए विवाह ना हो कवारे ही रहते हो अटल बिहारी वाजपेयी विवाहं न कृतवान् तर्हि प्रधानमंत्री अभवत् अरे डॉक्टर एपीजे अब्दुल कलाम विवाहं न कृतवान् सः तु राष्ट्रपति अभवत् देवी अरे जानाति राहुल गांधी किमर्थं विवाहं न करोति सः अपि प्रधानमंत्री भवितुम् इच्छति ओ सलमान खान विवाहं न कृतवान् सः तु बॉलीवुड का दबंग अस्ति दबंग एकः अहं भवत्याः सह विवाहं कृतवान् प्रधानमंत्री कौन कहे राष्ट्रपति की चर्चा नास्ति और तुम्हारे ठीक से पति भी नहीं हो पाए चलतु पंचायत न करोतु इधर उधर न पश्यतु शीघ्रं कार्य करोतु अद्य पर्यन्तम् अहम् अस्मिन् गृहे न निवसामि अहं शीघ्रमेव बहिर्गच्छामि दुश्मन मिलै सवेरे मगर मतलबी यार न मिले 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 रड़ुआ रहै जन्म भर मगर कर किसानार न मिले रड़ुआ रहै जन्म भर मगर कर किसानार न मिले रड़ुआ रहै जन्म भर मगर कर किसानार न मिले मगर मतलबी यार न मिले अस्तु अत्र संस्कृतं मिश्रितं नाट्यमासीत् भवन्तः श्रुतवन्तः आनन्दं स्वीकृतवन्तः अग्रे भुवनेश लक्षकार महाभागः अस्ति सः एकां लघुं कथां श्रावयिष्यति भुवनेश महोदय हाँ महोदय आं श्रावयतु भवान् एकः राजा आसीत् तस्य
राज्ञः राज्ये युद्धं प्रचलति। भीषणयुद्धे राज्ञः अनेके सैनिकाः मृताः। राज्ञः नगरे एका वृद्धा अपि आसीत्। वृद्धायाः 4 पुत्राः आसन्। राज्ञः समीपे सैनिकानाम् अभावः सञ्जातः। राज्ञः आदेशं प्रददाति, ग्रामीणजनाः युद्धाय आगच्छन्तु। सा वृद्धा विचारयति। विचारं कृत्वा सा वृद्धा स्वस्य प्रथमं पुत्रं युद्धाय प्रेषितवती। वृद्धायाः प्रथमः पुत्रः युद्धे गच्छति। प्रथमः पुत्रः युद्धे वीरतापूर्वकेण युद्धं करोति। बहु साहसपूर्वकेन युद्धं करोति। अनेकान् शत्रून् सः मारयति। बहु वीरतापूर्वकेन युद्धं करोति। तदनन्तरं सः प्रथमः पुत्रः वीरगतिं प्राप्तवान्। प्रथमपुत्रस्य शवः वृद्धायाः गृहम् आगच्छति। सा वृद्धा स्वस्य प्रथमपुत्रस्य शवं पश्यति। शवं दृष्ट्वा सा वृद्धा बहु प्रसन्ना भवति। प्रसन्नतापूर्वकेण सा वृद्धा मिष्टान्न वितरणं करोति। ग्रामीणजनाः पश्यन्ति सा एवं किमर्थं करोति। ग्रामीणजनाः तत्र आगच्छन्ति। ते वदन्ति, भवती मिष्टान्न वितरणं करोति, भवती तु प्रसन्ना अस्ति। भवत्याः पुत्रः दिवङ्गतः। भवती किमर्थं प्रसन्ना भवति? भवती किमर्थं मिष्टान्न वितरणं करोति? परन्तु सा वृद्धा प्रसन्नतापूर्वकेण मिष्टान्नं वितरति। सा वृद्धा वदति, चिन्ता मास्तु, चिन्ता मास्तु। ग्रामीणजनाः वृद्धायाः कथनं श्रुत्वा गृहं गच्छन्ति। सा वृद्धा किं करोति? स्वस्य द्वितीयपुत्रम् अपि युद्धाय प्रेषयति। वृद्धायाः द्वितीयपुत्रः युद्धे गच्छति। युद्धे द्वितीयपुत्रः वीरतापूर्वकेण युद्धं करोति। बहु साहसपूर्वकेण युद्धं करोति। द्वितीयपुत्रः अनेकान् शत्रून् मारयति। परन्तु द्वितीयपुत्रः अपि वीरगतिं प्राप्तवान्। द्वितीयपुत्रस्य शवः वृद्धायाः गृहम् आगच्छति। वृद्धा द्वितीयपुत्रस्य शवं पश्यति। शवं दृष्ट्वा सा वृद्धा पुनः बहु प्रसन्ना भवति। प्रसन्नतापूर्वकेण मिष्टान्नं वितरति। जनानां कृते मिष्टान्नं ददाति सा। जनाः, ग्रामीणजनाः वदन्ति, भवती एवं किमर्थं करोति? मिष्टान्नं मा वितरतु। भवत्याः द्वितीयपुत्रः अपि दिवङ्गतः, एवं मा करोतु। भवती रोदनं करोतु। सा वृद्धा वदति, चिन्ता मास्तु, अहं तु प्रसन्ना अस्मि। अहं बहु प्रसन्नः अस्मि। भवन्तः सर्वे मिष्टान्नं खादतु। मिष्टान्नं खादित्वा स्वस्वगृहं गच्छन्तु। राज्ञः युद्धं तु प्रचलति। सा वृद्धा किं करोति? तृतीयपुत्रम् अपि युद्धाय प्रेषयति। तृतीयपुत्रः युद्धे गच्छति। तृतीयपुत्रः अपि प्रसन्नतापूर्वकेन युद्धं करोति। साहसपूर्वकेन युद्धं करोति।
अनेकान् शत्रून् मारयति, परन्तु तृतीयपुत्रः अपि दिवङ्गतः। तृतीयपुत्रस्य शवः वृद्धायाः गृहम् आगच्छति। सा वृद्धा शवं पश्यति। शवं दृष्ट्वा सा वृद्धा पुनः प्रसन्ना भवति, मिष्टान्नवितरणं करोति। ग्रामीणजनाः आगच्छन्ति, ते वदन्ति, भवत्याः तृतीयः पुत्रः अपि दिवङ्गतः, मिष्टान्नवितरणं मा करोतु, रोदनं करोतु, प्रसन्ना मा भवतु। सा वृद्धा वदति, चिन्ता मास्तु। राज्ञः युद्धं तु प्रचलति। सा वृद्धा किं करोति? सा वृद्धा चतुर्थं पुत्रम् अपि युद्धाय प्रेषयति। चतुर्थः पुत्रः युद्धे गच्छति, वीरतापूर्वकेन युद्धं करोति, बहु साहसपूर्वकेन युद्धं करोति। चतुर्थः पुत्रः अनेकान् शत्रून् मारयति, परन्तु चतुर्थः पुत्रः अपि दिवङ्गतः। चतुर्थस्य पुत्रस्य शवं वृद्धायाः गृहम् आगच्छति। यदा चतुर्थस्य पुत्रस्य शवं गृहम् आगच्छति, सा वृद्धा शवं दृष्ट्वा रोदनं करोति, चित्कार पूर्वकेन सा रोदति। ग्रामीणजनाः आगच्छन्ति, ते वदन्ति, भवती मिष्टान्नवितरणं न करोति अधुना, भवती रोदनं करोति। अस्माभिः उक्तम् एवं न करणीयम्। भवती चतुर्थान् पुत्रान् प्रेषितवती, अधुना भवत्याः सेवां कः करिष्यति? भवत्याः चत्वारः पुत्राः दिवङ्गताः। सा वृद्धा माता चित्कार पूर्वकेन बारंबारं रोदनं करोति। ग्रामीणजनाः व्यङ्ग्यं कुर्वन्ति, भवती अधुना किमर्थं रोदिति? अस्माभिः उक्तं युद्धाय मा प्रेषयतु पुत्रान्, परन्तु भवती प्रेषितवती। सा माता, वृद्धा माता रोदनं करोति। सा माता वदति, बहु रोदनं कृत्वा सा वृद्धा माता वदति, भवन्तः जानन्ति अहं किमर्थं रोदामि? रोदनस्य कारणं किम् अस्ति भवन्तः जानन्ति? अहं तु सर्वदा प्रसन्ना भवामि, परन्तु राज्ञः युद्धं प्रचलति। मम चत्वारः पुत्राः दिवङ्गताः, वीरगतिं प्राप्तवन्तः। एषा चिन्ता नास्ति, चिन्ता अस्ति मम पंचमः पुत्रः नास्ति, यस्य कृते अहं युद्धे प्रेषयिष्यामि। पंचमः पुत्रः नास्ति इति मम दुःखस्य कारणम् अस्ति। धन्यवाद महोदय। अस्तु, हरि ओम। हरि ओम। बहु उत्तम रूपेण भवान् कथां स्थापितवान्। बहु उत्तमः सन्देशः अनया कथया वयं गृहीतवन्तः। आं महोदय। अस्तु, तत्पश्चात् देवभार्गव महोदयस्य क्रमः अस्ति, तत्पश्चात् गिरिजा भगिनी, तत्पश्चात् निसीम भगिनी, तत्पश्चात् पवन मदान महोदय। अस्तु, देवभार्गव महोदय श्रावयतु भवान्। मम कथां सिंहमूषका च। अस्तु। एकदा एकः सिंहः एकदा वृक्षस्य अधः स्वपिति। महोदय हिंदी अनुवाद भी समझाऊं? न भवान् तु यथा संस्कृतं जानाति, चिन्ता नास्ति। अशुद्धमपि वदतु, शुद्धमपि वदतु, श्रावयतु। एका मूषका आगच्छति, तस्य शरीरे च कूर्दति। एतेन सिंहः प्रबुद्धः भवति। सिंहः क्रुध्यति, कथयति च, रे मूषक, किं न जानासि अहं कः? अहं वनराजः, तव धृष्टता क्षमायोग्या नास्ति। अहम् इदानीमेव तं वधं करोमि।
भयभीतः मूषका वदति, भो वनराज, मयि दयां कुरु, अहं समये तव सहायतां करिष्यामि, इदानीं मां मुञ्च। सिंहः तं मूषकां मुञ्चति। एकदा सिंहः एकस्य व्याधस्य जाले बद्धः भवति। सिंहः बहुप्रयासं करोति, किन्तु जालात् मुक्तः न भवति। उच्चैः गर्जति, तदैव मूषकः आगच्छति। मूषकः वदति, भो वनराजः, चिन्तां मा कुरु, अहं जालं कर्तयिष्यामि, त्वां च मोचयिष्यामि। सा स्वदन्तैः जालं कृन्तति, सिंहः च मोचयति। सिंहः प्रसन्नः भवति, कथयति च, भो मित्र, क्षुद्रः जन्तुः अपि अस्माकं महान्तम् उपकारं कर्तुं शक्नोति इति अहम् अद्य अवगच्छामि। धन्यवादः मम प्राणानां रक्षायै इति। कहानी का अर्थ ये है कि किसी भी व्यक्ति को छोटा नहीं समझना चाहिए। बहु उत्तमं श्रावितं भवति। एतादृशः एव प्रयासः अस्यां शृङ्खलायां गिरिजा गेहलोत् भगिनी अस्ति, भवती अपि श्रावयतु। गिरिजा भगिनी। महोदय, अहं संस्कृतभाषायाः महत्त्वे वदिष्यामि किम्? अस्तु वदतु। आम् महोदय। संस्कृतभाषायाः महत्त्वं। देवभाषा वेदभाषा च भवति। संस्कृतं सम्यक् कृतम् इति संस्कृतम्। इयं भाषा देववाणी इति कथ्यते। संस्कृता परिष्कृता परिशुद्धा व्याकरण सम्बन्धी दोषादिरहिता भाषा संस्कृत भाषेति निगद्यते। सर्वविधदोष शून्यत्वादियं भाषा देवभाषा गीर्वाणगिः इत्यादिभिः शब्दैः सम्बोध्यते। अतो अन्या भाषा प्राकृतभाषा पदवी प्राप्ता। संस्कृत भाषा विश्वस्य सर्वासु भाषासु प्राचीनतमा सर्वोत्तम साहित्य संयुक्ता चास्ति। संस्कृत भाषायाः उपयोगिता एतस्मात् कारणात् वर्तते यद् एषैव सा भाषास्ति यतः सर्वासां भारतीयानाम् आर्यभाषाणाम् उत्पत्तिः बभूव। सर्वासाम् एतासां भाषाणाम् इयं जननी। मूलरूपज्ञानाय एतस्य आवश्यकता भवति। प्राचीने समये एषैव भाषा सर्वसाधारणा आसीत्। सर्वे जनाः संस्कृतभाषाम् एव वदन्ति स्म। संस्कृतभाषायामेव विश्वसाहित्यस्य सर्वप्राचीनग्रन्थाः चत्वारो वेदाः सन्ति, येषां महत्त्वमद्यापि सर्वोपरि वर्तते। वेदेषु मनुष्याणां कर्तव्याकर्तव्यस्य सम्यक्तया निर्धारणं वर्तते। व्याख्यानभूतां ब्राह्मणग्रन्थाः सन्ति। तदनन्तरम् अध्यात्मविषयप्रतिपादिका उपनिषदः सन्ति, यासां महिमा पाश्चात्यैरपि निःसङ्कोचं गीयते। ततश्च भारतगौरवभूताः षड्दर्शनग्रन्थाः सन्ति, ये विश्वसाहित्येऽद्यापि सर्वमान्याः सन्ति। ततश्च श्रौतसूत्राणां गृह्यसूत्राणां धर्मसूत्राणां वेदस्य व्याख्यानभूतानां षडङ्गानां च गणना भवति। संस्कृतं भाषायैव भारतस्य प्राणभूता भाषास्ति। एषैव समस्तं भारतवर्षमेकसूत्रे बध्नाति। भारतीयगौरवस्य रक्षणाय एतस्याः प्रचारप्रसारश्च सर्वकर्तव्यः। अस्तु, धन्यवाद महोदय। धन्यवादः भगिनी, भवती तु सम्पूर्णं निबन्धम् अपि। अस्तु, निशि अरोरा भगिनी, भवती किं श्रावयिष्यति? महोदय, आं, भवती श्रावयतु। आपकी आवाज सही नहीं आ एकदा रही। एकिका आसीत्। अभी आ रही है सर? हाँ, वदतु। एकदा संसारस्य निस्सारता मम कथां शीर्षकम् अस्ति। आम्। एकदा एका बालिका आसीत्। आम्।
सा तस्मिन् भ्रातेन सह पठितुं गतवती। पाठशाले तत् दिवसे अवकाशः अभवत्। प्राचार्यमहोदय एकः कर्मचार्यस्य मृत्युसूचना अघोषयत्। बालिका दुःखी अभवत्। बालिका बहु अरोदत्। शिक्षकः तेन समयः उपविशति। आम् जातं हि ध्रुवो मृत्युः ध्रुवो जनश्च च। अस्तु ता दिवसा अलिका संसारतः ग्रहणं कृत्वा परं शान्तिं प्राप्तवती। अस्तु बहु उत्तमम्। धन्यवाद। धन्यवादः भगिनी, बहु उत्तमरूपेण भवती श्रावितवती। उत्तमः प्रयासः। पवन मदान महोदय, भवान् अपि श्रावयतु। पवन मदान महोदय, आपकी आवाज नहीं आ रही है। जी महोदय। आम् आम् शुभ संध्या। अहं प्रयासं करिष्यामि। अस्तु। जी जी, मेरी आवाज आ रही है अब? आम् आम् सम्यक् रूपेण। हेलो भ्राता। आम् आम् वदतु महोदय। किञ्चित् 10 वर्षे जी किञ्चित् 10 वर्षे पूर्वं द्वौ चिकित्सकाः आसीत्। चिन्तां मा करोतु। तेषाम् एकः तेषाम् एकः पुत्रं चिन्मय नामनः अस्ति। आम् चिन्मय अत्र 15 वर्षे विज्ञानं पठति। विज्ञान विषय सना विशेष रूपेण प्रयासं भवान लिखितवान अथवा न लिखितवान? नो मैंने लिखा नहीं। एक्चुअली मुझे पता नहीं था कि आज अस्तु करना। मैंने क्लास अटेंड नहीं करी थी, अस्तु अस्तु। तो तर्हि भवान् इसलिए एवं मैंने करोतु, लिखा नहीं, मुझे लिखतु, पता नहीं था। अद्य लिखतु एकवारं न। ओके जी। अस्तु, तथापि बहु उत्तमः प्रयासः अस्ति भवताम्। ओके जी। प्रदीप कुमार महोदयः, आं महोदय। भवान् कथां नमो नमः। श्रावयिष्यति एकां लघ्वीम्। इदानीमेव। यदि भवान् जानाति चेत् श्रावयतु, यदि न इदानीं न स्मरणे अस्ति चेत् श्रावयतु, नास्ति चेत् नास्ति चिन्ता। न, इदानीं तु नास्ति महोदय। अस्ति, परन्तु इदानीं भोजनं पचामि न, तर्हि अस्तु अस्तु कथं अस्तु वदिष्यामि। अस्तु अस्तु। प्रह्लाद कुमार महोदय, प्रिया कुमावत भगिनी, प्रिया कुमावत आं भगिनी। महोदय। महोदय पूर्वं तु क्षम्यताम्, अद्य किञ्चित् समये न मिलितवती। तदा अहम् अधुना हिन्दी मध्यं दृष्ट्वा संस्कृतं वदामि। कोऽपि त्रुटिः अभवत् तर्हि क्षम्यतां आम् वदामि। मधुरवचनम्। आमां लघ्वीं कथां स्यात्। कथा नास्ति महोदय, मधुरवचनम्। अस्तु अस्तु श्रावयतु। कस्यापि मनुष्ये कोऽपि कूटवचनं न कथयते। मधुरभाषणम् उक्तवान्। मधुरभाषणे एषः गुणः अस्ति, तस्य मनुष्य संसारस्य स्वकीयं वशे कर्तुं शक्यते। मधुरभाषी व्यक्ति सर्वे जनानां प्रेम श्रद्धा प्रतिष्ठा विश्वासस्य च दृश्यते। आम् मधुरभाषणं सर्वासां गुणानाम् आधारशिला अस्ति। भाषणे मधुरता एव सत्ये अपि मिश्रणं भविष्यति। अस्तु मधुर सत्ये
मधुर सत्य वचन च एव वदनीय। आम् महोदय बहु उत्तमं। प्रियांशु शर्मा भगिनी। आं महोदय। प्रियांशु शर्मा अस्तु। राजेश पारिक महोदय। मम एकं मङ्गलाचरणं अस्तु वदिष्यामि। अहं वदिष्यामि, वदतु भगिनि। अहम् उच्चैरश्यति मन्दतामरसतां जाग्रत्कलङ्कैरव ध्वंसं हस्तयति च या सुमनसामुल्लासिनी मानसे दृष्टोद्यन्मदनाशनार्ची रमला लोकत्रयी दर्शिका सा नेत्रतैः खण्डपरशोर्वाग्देवता दिव्यतु। धन्यवाद महोदय। धन्यवादः भगिनी। रूपाली गुर्जर भगिनी। सुनीता शर्मा भगिनी। आं महोदय, नमो नमः। नमो नमः। भवती श्रावयतु किमपि। एकं गीतं श्रावयितुम् इच्छामि। अस्तु श्रावयतु। मे जनगणराष्ट्रनिवासिनः कुरुताश्रुलोचने भरिते गतिवीरां प्राप्तः वीरः स्मरत् तद्बलिदानम्। मे जनगणराष्ट्रनिवासिनः कुरुताश्रुलोचने भरिते गतिवीरां प्राप्तः वीरः स्मरत् तद्बलिदानम्। मा विस्मरत् तानेवं तद्धेतुवदेयं गाथा गतिवीरां प्राप्तः वीरः स्मरत् तद्बलिदानम्। हिमराजो यदासीद्रञ्जितः सङ्कटमय्यासि निशितः प्राणान्तं ये युयुधिरे प्राणान्तं ये युयुधिरे दिवङ्गतः निजवपुषा भूसङ्गीने धृतबालः सुप्तः ते मरत्यागिनः गतिवीरां प्राप्तः वीरः स्मरत् तद्बलिदानम्। अस्तु महोदय। बहु उत्तमं गीतवती भवती। लिप्तिरेखा। धन्यवादः। लिप्तिरेखा भगिनी अस्ति। लिप्तिरेखा इति नाम्ना। आं भवती श्रावयिष्यति वा किमपि? श्रावयतु। आपकी आवाज सही नहीं आ रही। संभाषणकक्षाविषये अहं किञ्चित् वदामि। वदतु। महोदयः अस्मान् बहु सम्यक् पाठयति, बहु सरलतया पाठयति। संभाषणकक्षायाम् आगत्य अहं बहु संस्कृतशब्दान् वदामि। अहं संस्कृतेन सम्भाषणं कर्तुम् अपि प्रयत्नं। अस्तु। लिप्तिरेखा भगिनी भवती मम पार्श्वे। सर्वे छात्राः। महोदय ध्वनिः सम्यक् नास्ति। लिप्तिरेखा भगिनी भवती एवं करोतु, लिखित्वा प्रेषयतु। अस्तु। इदानीं वयं अस्माकं समूहे वेदांश दीक्षित महाभागः अस्ति। वेदांश महोदय भवान् लघ्वीं कथां श्रावयिष्यति इदानीं स्मरणे अस्ति चेत्। वेदांश दीक्षित महोदय। सम्भवतः तत्र कापि नेट्वर्क् समस्या अस्ति। अस्तु। वयमेकं मम पुत्री मम गौरवम् इति संस्कृतचलच्चित्रं द्रक्ष्यामः। तत्पश्चात् कक्षायाः समापनं करिष्यामः। नाटकमस्ति मम
पुत्री मम गौरवम्। यदि अवसरः प्राप्येत तदा बालिकया अपि बालकवत् महत् कार्यं कर्तुं शक्यते। किञ्च पुंस्त्वात् वरं मन्ये स्त्रीत्वं भो सुहृदो मम। यो न देवैर्हतः पूर्वं महिषा दुर्गया हतः इत्युक्त्वा विरमाम्यहम्। धन्यवादः। एषा आसीत् बालिका रक्षते बालिका पाठयते इति विषयमाधारीकृत्य भाषणस्पर्धायाः अन्तिमा प्रतिभागिनी मीना। सम्प्रति परिणामस्य घोषणायाः अवसरः। अद्यतन भाषणस्पर्धायाः विजेत्री अस्ति 12 कक्षायाः मीना। अंकित महोदय अस्ति गुरुजी। भाषणस्पर्धायां विजेत्री अहम्। एतत् सर्वम् अनन्तरं प्रथमम् अन्तः गच्छ। शीघ्रं विद्यालयवस्त्राणि परिवर्त्य नूतनानि वस्त्राणि परिधार्य अतिथिभ्यः पानीयं नय। एते अतिथयः के? अरे पार्श्ववर्तिने ग्रामस्य प्रमुखः काशीरामः सपुत्रेण सह तव विवाहार्थम् आयातः। मम पुत्री तत्र गत्वा सम्राज्ञी भविष्यति। तर्हि वर्धापनानि सुनिश्चितोऽयं सम्बन्धः महत् सौभाग्यं। मम निर्धनस्य पुत्रीं भवन्तः अङ्गीकृतवन्तः। आजीवनमहं भवतां ऋणी। अरे न तस्य आवश्यकता नास्ति। अस्तु सम्प्रति वयं गच्छामः। सपदि वरयात्रां नीत्वा आगमिष्यामि। अस्तु अस्तु अवश्यम्। अम्ब अहं सम्प्रति विवाहं कर्तुं न इच्छामि। अहम् इतोपि पठितुं कामये। अहं पठित्वा शिक्षिका भवितुम् इच्छामि। सम्प्रति अलमध्ययनेन अस्माकं गृहे बालिकानां गृहात् बहिर्गत्वा कार्यकरणस्य परम्परा नास्ति। यदि मीनायाः इच्छा अध्ययनस्य अस्ति तदा कृपया अनुमतिं यच्छतु। अधुना अनेकाः बालिकाः पठितुं गच्छन्ति। पाकशालायाम् अध्ययनस्य किं प्रयोजनं? बालिकाः गृहे एव शोभन्ते, न तु बहिः अटन्त्यः। पुनश्च अध्ययनस्य कृते धनमपेक्षितम्। आवश्यकता नास्ति। मम शिक्षिका कथयति यत् बोर्ड परीक्षायाम् उत्तमान् अंकान् ये प्राप्नुवन्ति तेभ्यः छात्रेभ्यः छात्रवृत्तिः दीयते सर्वकार पक्षतः। तूष्णीं भव। त्वं तव शिक्षिका च उभे एव सर्वं जानीतः इति मन्ये। सम्प्रति शृणु अवधानेन। अहं काशीरामाय वचनं दत्तवान् अस्मि। अग्रिममासस्य पूर्णिमायां तव विवाहः निश्चितः काशीरामस्य पुत्रेण सह। अम्ब भवान् क्रोधं मा करोतु। त्वं मध्ये मा वद। मया आजीवनं तव पुत्रीणाम् उदरपूर्तये एव कार्यं न करणीयम्। क्रमेण त्वया 3 बालिकाः प्रसूताः। प्रतीयते यत् तव गर्भे 4थी अपि कन्या एव। न जाने ईश्वरः कस्य पापकर्मणः कृते मां दण्डयति। इच्छा तु भवति यत् कुत्रापि गत्वा कूपे पतामि। तात तस्मादेव अहं कथयामि यत् अहं पुत्रवदेव भवतः सहायिका भवितुम् इच्छामि। मम अन्तिमः निर्णयः अग्रिमे मासे तव विवाहः भविष्यति एव। अतः परं किमपि श्रोतुं नेच्छामि। तात भवान् मम विवाहं कर्तुम् इच्छति तदहं भवतः आज्ञाम् अङ्गीकरिष्यामि। परन्तु कृपया बोर्ड परीक्षायाम् उपस्थातुं माम् अनुमन्यताम् इति मम अन्तिमा प्रार्थना। पश्चात् यथा भवतः आदेशः तथैव करिष्यामि। कथं भवान् एतादृशः निष्ठुरः? अस्याः प्रार्थना कथं न स्वीकरोति? भवतु, परन्तु परीक्षायाः आरम्भं यावत् गृहे एव अनया भवितव्यम्।
परीक्षातः परम् अध्ययनमपि त्याज्यम्। यादेन दित्तं रे यादेन। अरे गोपाल अहो मंगल कथमसि त्वं? अरे आम विवाहस्य सर्वा व्यवस्था जाता न वा? सैव मम चिन्ता। किञ्चित् धनम् अपेक्षितम्। 1,00,000 रूप्यकाणि। 1,00,000 रूप्यकाणि? चिन्ता मास्तु, धनस्य व्यवस्थाम् अहं करिष्यामि। कतिपय पत्राणि तव हस्ताक्षराणि वाञ्छन्ति, सद्येव रूप्यकाणि नयतु। आगच्छतु ते। त्वमत्र उपविश उपविश। अहं धनम् अनुबन्धपत्रं च आनयामि। अरे अरे उपविश उपविश। पश्य अनुबन्धपत्रम्। अत्र सर्वं लिखितमस्ति यत् त्वं मत्सकाशात् 1,00,000 रूप्यकाणि स्वीकरोषि, वर्षद्वये पुनः दास्यसि च। तावत् तव कृषिक्षेत्रं मत्पार्श्वे भविष्यसि। परन्तु अरे निक्षेपस्य आवश्यकता नास्ति, भवान् मम मित्रं। परन्तु भवतः भ्रातृजायाः विश्वासाय करोमि एतत्। अत्र हस्ताक्षराणि करोतु। अहं तु निरक्षरः, हस्ताक्षराणि न जानामि। अङ्गुष्ठचिह्नं स्वीकरोतु। आमाम्। अरे गीतापि अत्रैव आगच्छति। गीते अत्र आगच्छ। गीते धात्रा मङ्गलेन महान् उपकारः कृतः अस्मासु। विवाहनिमित्तं 1,00,000 रूप्यकाणि व्याजरहितं ऋणं च ददाति एषः। धन्यवादः भ्राता। अरे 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 धन्यवाद किमर्थं? मीना ममापि पुत्रीवदस्ति। अस्मिन् पत्रे किं लिखितम्? अरे किमपि न। अहं पठामि। अरे न न, अरे ऐसा भाषा वाक्यलेन लिखिता। एकवारं पठामि तु। अरे अहं सुन्दरः, मम कृषिक्षेत्रस्य विक्रयम् 1,00,000 रूप्यकैः मङ्गलाय करोमि। इतः परं तस्मिन् कृषिक्षेत्रे मम अथवा मम परिवारस्य किञ्चिदपि अधिकारः न भविष्यति। अरे दुष्टवञ्चक, तथा किमपि नास्ति रे। मित्रघातक। अरे गोपाल, नगरात् एकं कार्यानम् आगतम्। तव गृहे ते सर्वे त्वां प्रतीक्षन्ते। त्वां तु अनन्तरं द्रक्ष्यामि। मीने, त्वया रक्षितोऽहम् अस्मात् वञ्चकात्। सम्प्रति गृहं चलामः। प्रियदर्शकः, अहमस्मि सम्प्रति बसेडि ग्रामे। मया सह वर्तते मीना कुमारी। अस्मिन् वर्षे 12 बोर्ड परीक्षायाः विज्ञानवर्गे मीना सम्पूर्णेऽपि राज्ये प्रथमं स्थानं प्राप्तवती। मीने तव सफलता सर्वासां बालिकानां कृते प्रेरिका। एतस्याः सफलतायाः श्रेयः कस्य वर्तते? मम एतस्य सफलतायाः श्रेयः मम गुरूणां, मम स्नेहमयः मातुः, विशेषतः मम पितुः वर्तते। महोदय, भवतः पुत्री सम्पूर्णेऽपि प्रदेशे प्रथमं स्थानं प्राप्तवती। अभूतपूर्वा इयं सफलता। अस्य लघुग्रामस्य पुत्री अद्य कण्ठामाणिक्यवत् भासते। भवतः अभिमतं किम्? यत् मम पुत्री मम गौरवं मम नेत्रे उद्घाटिते। पुत्रः वा पुत्री वा समाने एव भवतः। यावत् मीना अध्ययनं कामयते तावत् सा अध्ययनं कुर्यात्। रक्षणीया ततः कन्या, पाठनीया प्रयत्नतः। रक्षिता पाठिता कन्या, किं किं हितं न साधये।
अस्तु, धन्यवादः सर्वेभ्यः। भवन्तः अस्य नाटकस्य अर्थं ज्ञातवन्तः वा? आं महोदय। कृष्णकांत महोदय, अंकित आं महोदय महोदय। अस्ति। हम नाटके सन्ति। अस्तु, हाँ। श्वः अस्माकं समापनसत्रं वर्तते, कक्षायाः समापनसत्रं। भवतां सर्वेषाम् उपस्थितिः बहु आवश्यकी अस्ति। तो भवन्तः एव कक्षायाः महत्वपूर्णछात्राः सन्ति, ये प्रतिभवन्तः। अतः भवन्तः श्वः अवश्यमेव वादने कक्षायाम् आगच्छन्तु, अन्यान् अपि प्रेरयन्तु ये आगन्तुं शक्यन्ते। तथा च श्वः वयं पुनः मिलामः। तत्पश्चात् अस्याः कक्षायाः समाप्तिं करिष्यामि। अहं बहु प्रयासं कृतवान् यत् पूर्णरूपेण कृतं पाठयामि, परन्तु सर्वस्य एका निर्धारिता सीमा भवति। ऑनलाइन कक्षा अस्ति, तस्यापि एका सीमा भवति। अत्र नेट् समस्या भवति, अन्तर्जाल समस्या, कस्यचित् दूरवाण्यां कापि समस्या भवति। अतः यथा अध्ययनम् आवश्यकं स्यात् तथा न भवितुं शक्यते इति अहमपि जानामि। परन्तु प्रयासं करोमि यत् 100% न तु 50% अपि लाभं भवेत्। किञ्चित् लाभः स्यात्, भवन्तः संस्कृतभाषां वक्तुं समर्थाः भवेयुः इति अहमपि कामये। अस्माकं संस्कृतभारतीसंस्था अपि कामये यत् भवन्तः सर्वे संस्कृतभाषायां स्वयं प्रथमं तु समर्थाः भवन्तु सम्भाषणे, अनन्तरम् अन्यान् अपि प्रेरयन्तु, अन्यान् अपि शिक्षन्तु। अस्तु, तर्हि श्वः वयं पुनः मिलामः अस्मिन्नेव समये। कल्याणमन्त्रम् उक्त्वा कक्षायाः विरामं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम तो धन्यवादः सर्वेभ्यः। विशाल महोदय, आम्, नमो नमः महोदय। नमो नमः गुरुजी। सुस्वागतम महोदय। नमो नमः गुरुजी। नमो नमः महोदय। आं, पृच्छतु भगिनी। विशाल महोदय, आगामि शिबिरस्य अहं किञ्चित् अत्र चर्चा करिष्यामि। तर्हि भवान् अधुना पिधानं कक्षापिधानं मा कुर्वन्तु। अस्तु अस्तु, वदतु। अन्ये सर्वे जनाः तु गच्छन्तु। अगर भवान् पार्श्वे समये नास्ति तर्हि गच्छतु। किञ्चित् वार्ता करिष्यामि। आं, भवती वदतु, का वार्ता अस्ति? आम्, वेदांत महोदय। हरि ओम वेदांत महोदय। वेदांत दीक्षित महोदय अस्ति वा? वेदांत दीक्षित महोदय अस्ति, परन्तु सः न वदति किम्। इदानीं सम्भवतः नेट् समस्या अस्ति। महोदय, भवतः पार्श्वे समयः अस्ति तर्हि अत्र तिष्ठतु, नो चेत् अहं किञ्चित् वार्ता करिष्यामि। अत्र आगामि शिबिरस्य कथं केन प्रकारेण भविष्यति तेन विषये उक्तम्। आम्, मम वार्तां शृणोतु ध्यानपूर्वक, हिंदी भाषा में सुनिए। आगामी जो शिविर रहेगा उसके वेदांत महोदय से बात करके और उसकी पूरी सूचना, पूरा कार्यक्रम का विवरण लिंक सहित इस समूह में भेज दिया जाएगा, है ना। जो भी लोग उसमें जुड़ना चाहेंगे उस लिंक से उस समूह में जुड़ जाएंगे वो। न अधुना करिष्यामि। अधुना वेदांत महोदय, प्रदीप महोदय, आगामि शिबिरे अहं प्रदीप महोदय एव पाठिष्यामि। तर्हि अधुना किञ्चित् चर्चा करिष्यामि। वेदांत महोदय कुत्र अस्ति? प्रदीप महोदय, भवान् वेदांत महोदय पार्श्वे सन्देशं प्रेषयतु। अस्तु, भवन्तः चर्चां कृत्वा वदन्तु। अन्ये सर्वे जनाः तु गच्छन्तु। अस्तु, सर्वे गमिष्यन्ति। भवान् कक्षा पिधानं मा कुर्वन्तु। अहं चर्चा कृत्वा पिधानं करिष्यामि। अगर भवान् पार्श्वे समयः अस्ति चेत् तिष्ठतु, नो चेत् भवान् अपि गच्छितुं शक्यते। प्रदीप महोदय, एकवारं भवान्
वेदांत महोदय पार्श्वसन्देशे प्रेषयतु। अहं कृतवान्। पृच्छतु। न सः किमपि न वदति। किम् अभवत्? भवान् सूचनां न दत्तवान्? अहं पूर्वमेव दत्तवान्, सः उक्तवान् अहम् आगमिष्यामि, परन्तु इदानीं सः किमपि न वदति। अहं वाट्सप् उपरि अपि सन्देशं प्रेषितवान्, परन्तु अधुना भवान् दूरवाणीं करोतु। आम्। प्रह्लाद महोदय भवान् गच्छतु। राजेश पारिक भवती अपि